अथ श्री अनन्तपद्मनाभमङ्गलस्तोत्रम्। श्रियः कान्ताय कल्याण निधये निधयेऽर्थिनां श्रीशेषशायिनेऽनन्त पद्मनाभाय मङ्गलम्। स्यानन्दूरपुरी भाग्य भव्यरूपाय विष्णवे आनन्दसिन्धवे अनन्त पद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे हरिलक्ष्मीसमेताय पद्मनाभाय मङ्गलम्। श्रीवैकुण्ठविरक्ताय शङ्खतीर्थाम्बुधिः तटे रमया रममाणाय पद्मनाभाय मङ्गलम्। अशेषचिदचिद्वस्तु शेषिणे शेषशायिने अशेषदायिने अनन्त पद्मनाभाय मङ्गलम्। यत्पदं परमं सेव्यं सदा पश्यन्ति सूरयः सेनापतिमुखास्तस्मै पद्मनाभाय मङ्गलम्। चतुर्मुखेश्वरमुखे पुत्रपौत्रादिशालिने समस्तपरिवाराय पद्मनाभाय मङ्गलम्। दिवाकर्यतीशान योगिहत्पद्मभावने परस्मै ब्रह्मणे अनन्त पद्मनाभाय मङ्गलम्। पराकुंसप्रबन्धोक्ति प्रथिताय परात्मने पूर्णाय महते अनन्त पद्मनाभाय मङ्गलम्। वञ्चिभूपशिरोरत्न रश्मिनीराजिताङ्घ्रये वञ्चिताखिलदायास्तु पद्मनाभाय मङ्गलम्। सर्वावयवसौन्दर्य सौवर्णसुषमायुषे सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम्। योगेश्वराय कृष्णाय नरसिंहाय योगिने योगमुद्राभिरामाय पद्मनाभाय मङ्गलम्। अनन्तपुरनाथाय निरन्तरदयामुचे अनन्तपद्मनाभाय नित्यश्रीः नित्यमङ्गलम्। इति श्री अनन्तपद्मनाभमङ्गलस्तोत्रम्। अथ श्री गरुडकवचम्। श्रीगणेशाय नमः। अस्य श्री गरुडकवचस्तोत्रमन्त्रस्य नारद ऋषिः, वैनतेयो देवता, अनुष्टुप्छन्दः। मम श्री वैनतेय प्रीत्यर्थे जपे विनियोगः। शिरो मे गरुडः पातु ललाटं विनतासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुरार्चितः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्यसूतानुजः कण्ठं भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः नखान्नखायुधः पातु कच्छौ मुक्तिफलप्रदः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजः कटिं पातु सुधाहरः उरु पातु महावीरः जानुनी चण्डविक्रमः जङ्घे दण्डायुधः पातु गुल्फो विष्णुरथः सदा सुपर्णः पातु मे पादौ तार्क्ष्यपादाङ्गुली तथा रोमकूपानि मे वीरो त्वचं पातु भयापहा। इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदं यः पठेत् प्रातरुत्थाय विषदोषं प्रणश्यति। त्रिसन्ध्यं यः पठेन्नित्यं बन्धनात् मुच्यते नरः। द्वादशाहं पठेद्यस्तु मुच्यते शत्रुबन्धनात्। एकवारं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः। वज्रपञ्जरनामेदं कवचं बन्धमोचनम्। इति श्री नारद गरुण संवादे श्री गरुण कवचम्। अथ श्री विष्णुस्तुतिः। नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणाराशे नमस्ते नन्दविक्रम। गोविन्दाय सुरेशाय अच्युताय व्ययाय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे। लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः। अनन्तायादिबीजाय आद्यायाखिलरूपिणे। यज्ञाय यज्ञपतये माधवाय मुरारये जलस्थाय स्थलस्थाय सर्वगाय मलात्मने। सच्चिद्रूपाय सौम्याय नमः सर्वार्घनाशिने। नमः कालाय कलये कामितार्थप्रदाय च। नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय वेधसे विश्ववासिने। सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः। ऋषिकेशाय धैर्याय नमस्ते मोक्षदायिने। पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते। आग्रेसराय तुलाय आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय जितामित्राय जीविने। वेदवेद्याय विश्वाय नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने। धुरन्धराय धुर्याय धराधाराय ते नमः। नारायणाय सर्वाय राक्षसानीकवैरिणे। गुह्याय गुह्यपतये गुरवे गुणधारिणे। कारुण्याय शरण्याय कान्तायामृतमूर्तये। केशवाय नमस्तेस्तु नमो दामोदराय च। सङ्कर्षणाय सर्वाय नमस्त्रैलोक्यपालिने। भक्तप्रियाय हर्ये नमः सर्वार्तिनाशिने। नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णो पाहि मां करुणाकर। अथ श्री अनन्तपद्मनाभमङ्गलस्तोत्रम्। श्रियः कान्ताय कल्याण निधये निधयेऽर्थिनां। श्रीशेषसायिने अनन्त पद्मनाभाय मङ्गलं। श्यानन्दूरपुरी भाग्य भव्यरूपाय विष्णवे। आनन्दसिन्धवे अनन्त पद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे। हरिलक्ष्मीसमेताय पद्मनाभाय मङ्गलम्। श्रीवैकुण्ठविरक्ताय शङ्खतीर्थाम्बुधेः तटे। रमया रममाणाय पद्मनाभाय मङ्गलम्। अशेषचिदचिद्वस्तु शेषिणे शेषसायिने। अशेषदायिने अनन्त पद्मनाभाय मङ्गलम्। यत्पदं परमं सेव्यं सदा पश्यन्ति सूरयः। सेनापतिमुखास्तस्मै पद्मनाभाय मङ्गलम्। चतुर्मुखेश्वरमुखे। पुत्रपौत्रादिशालिने समस्तपरिवाराय पद्मनाभाय मङ्गलम्। दिवाकर्यतीशान योगिहत्पद्मभावने परस्मै ब्रह्मणे अनन्त पद्मनाभाय मङ्गलम्। पराकुंसप्रबन्धोक्ति प्रथिताय परात्मने पूर्णाय महते अनन्त पद्मनाभाय मङ्गलम्। वञ्चिभूपशिरोरत्न रश्मिनीराजिताङ्घ्रये वञ्चिताखिलदायास्तु पद्मनाभाय मङ्गलम्। सर्वावयवसौन्दर्य सौवर्णसुषमायुषे सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम्। योगेश्वराय कृष्णाय नरसिंहाय योगिने योगमुद्राभिरामाय पद्मनाभाय मङ्गलम्। अनन्तपुरनाथाय निरन्तरदयामुचे अनन्तपद्मनाभाय नित्यश्रीः नित्यमङ्गलम्। इति श्री अनन्तपद्मनाभमङ्गलस्तोत्रम्। अथ श्री गरुडकवचम्। श्रीगणेशाय नमः। अस्य श्री गरुडकवचस्तोत्रमन्त्रस्य नारद ऋषिः, वैनतेयो देवता, अनुष्टुप्छन्दः। मम श्री वैनतेय प्रीत्यर्थे जपे विनियोगः। शिरो मे गरुडः पातु ललाटं विनतासुतः, नेत्रे तु सर्पः पातु कर्णौ पातु सुरार्चितः, नासिकां पातु सर्पारिः वदनं विष्णुवाहनः, सूर्यसूतानुजः कण्ठं भुजौ पातु महाबलः, हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः, नखान्नखायुधः पातु कच्छो मुक्तिफलप्रदः, स्तनौ मे विहगः पातु हृदयं पातु सर्पः, नाभिं पातु महातेजः कटिं पातु सुधाहरः, उरु पातु महावीरः जानुनी चण्डविक्रमः, जङ्घे दण्डायुधः पातु गुल्फो विष्णुरथः सदा, सुपर्णः पातु मे पादौ तार्क्ष्यपादाङ्गुली तथा, रोमकूपानि मे वीरो त्वचं पातु भयापहा। इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदं यः पठेत् प्रातरुत्थाय विषदोषं प्रणश्यति। त्रिसन्ध्यं यः पठेन्नित्यं बन्धनात् मुच्यते नरः, द्वादशाहं पठेद्यस्तु मुच्यते शत्रुबन्धनात्, एकवारं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः। वज्रपञ्जरनामेदं कवचं बन्धमोचनम्। इति श्री नारदगरुडसंवादे श्रीगरुडकवचम्। अथ श्री विष्णुस्तुतिः। नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणाराशे नमस्ते नन्दविक्रम। गोविन्दाय सुरेशाय अच्युतायाव्ययाय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे। लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः। अनन्तायादिबीजाय आद्यायाखिलरूपिणे। यज्ञाय यज्ञपतये माधवाय मुरारये जलस्थाय स्थलस्थाय सर्वगाय मलात्मने। सच्चिद्रूपाय सौम्याय नमः सर्वार्घनाशिने नमः कालाय कलये कामितार्थप्रदाय च नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः विश्वेशाय विशालाय वेधसे विश्ववासिने सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः ऋषिकेशाय धैर्याय नमस्ते मोक्षदायिने पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते आग्रेसराय तुलाय आग्रेसरायात्मने नमः जनार्दनाय जैत्राय जितामित्राय जीविने वेदवेद्याय विश्वाय नारसिंहाय ते नमः ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने धुरन्धराय धुर्याय धराधाराय ते नमः नारायणाय सर्वाय राक्षसानीकवैरिणे गुह्याय गुह्यपतये गुरवे गुणधारिणे कारुण्याय शरण्याय कान्तायामृतमूर्तये केशवाय नमस्तेस्तु नमो दामोदराय च सङ्कर्षणाय सर्वाय नमस्त्रैलोक्यपालिने भक्तप्रियाय हर्ये नमः सर्वार्तिनाशिने नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णो पाहि मां करुणाकर। अथ श्री अनन्तपद्मनाभमङ्गलस्तोत्रम्। श्रियः कान्ताय कल्याण निधये निधयेऽर्थिनां श्रीशेषशायिने अनन्त पद्मनाभाय मङ्गलं स्यानन्दूरपुरी भाग्य भव्यरूपाय विष्णवे आनन्दसिन्धवे अनन्त पद्मनाभाय मङ्गलं हेमकूटविमानान्तः भ्राजमानाय हारिणे हरिलक्ष्मीसमेताय पद्मनाभाय मङ्गलं श्रीवैकुण्ठविरक्ताय शङ्खतीर्थाम्बुधेः तटे रमया रममाणाय पद्मनाभाय मङ्गलम् अशेषचिदचिद्वस्तु शेषिणे शेषशायिने अशेषदायिने अनन्त पद्मनाभाय मङ्गलं यत्पदं परमं सेव्यं सदा पश्यन्ति सूरयः सेनापतिमुखास्तस्मै पद्मनाभाय मङ्गलं चतुर्मुखेश्वरमुखे पुत्रपौत्रादिशालिने समस्तपरिवाराय पद्मनाभाय मङ्गलं दिवाकर्यतीशान योगिहत्पद्मभावने परस्मै ब्रह्मणे अनन्त पद्मनाभाय मङ्गलं पराकुंसप्रबन्धोक्ति प्रथिताय परात्मने पूर्णाय महते अनन्त पद्मनाभाय मङ्गलं वञ्चिभूपशिरोरत्न रश्मिनीराजिताङ्घ्रये वञ्चिताखिलदायास्तु पद्मनाभाय मङ्गलं सर्वावयवसौन्दर्य सौवर्णसुषमायुषे सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलं योगेश्वराय कृष्णाय नरसिंहाय योगिने योगमुद्राभिरामाय पद्मनाभाय मङ्गलम् अनन्तपुरनाथाय निरन्तरदयामुचे अनन्तपद्मनाभाय नित्यश्रीः नित्यमङ्गलम्। इति श्री। अनन्तपद्मनाभमङ्गलस्तोत्रम्। अथ श्री गरुडकवचम्। श्रीगणेशाय नमः। अस्य श्री गरुडकवचस्तोत्रमन्त्रस्य नारद ऋषिः, वैनतेयो देवता, अनुष्टुप्छन्दः। मम श्री वैनतेय प्रीत्यर्थे जपे विनियोगः। शिरो मे गरुडः पातु, ललाटं विनतासुतः, नेत्रे तु सर्पः पातु, कर्णौ पातु सुरार्चितः, नासिकां पातु सर्पारिः, वदनं विष्णुवाहनः, सूर्यसुतानुजः कण्ठं, भुजौ पातु महाबलः, हस्तौ खगेश्वरः पातु, कराग्रे तरुणाकृतिः, नखान्नखायुधः पातु, कच्छो मुक्तिफलप्रदः, स्तनौ मे विहगः पातु, हृदयं पातु सर्पः, नाभिं पातु महातेजः, कटिं पातु सुधाहरः, उरु पातु महावीरः, जानुनी चण्डविक्रमः, जङ्घे दण्डायुधः पातु, गुल्फो विष्णुरथः सदा, सुपर्णः पातु मे पादौ, तार्क्ष्यपादाङ्गुली तथा, रोमकूपानि मे वीरो, त्वचं पातु भयापहा। इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदं, यः पठेत् प्रातरुत्थाय विषदोषं प्रणश्यति। त्रिसन्ध्यं यः पठेन्नित्यं बन्धनात् मुच्यते नरः। द्वादशाहं पठेद्यस्तु मुच्यते शत्रुबन्धनात्। एकवारं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः। वज्रपञ्जरनामेदं कवचं बन्धनमोचनम्। इति श्री नारदगरुडसंवादे श्रीगरुडकवचम्। अथ श्री विष्णुस्तुतिः। नमस्ते देवदेवेश, नमस्ते भक्तवत्सल, नमस्ते करुणाराशे, नमस्ते नन्दविक्रम। गोविन्दाय सुरेशाय अच्युतायाव्ययाय च, कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे। लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः। अनन्तायादिबीजाय आद्यायाखिलरूपिणे। यज्ञाय यज्ञपतये माधवाय मुरारये, जलस्थाय स्थलस्थाय सर्वगाय मलात्मने। सच्चिद्रूपाय सौम्याय नमः सर्वार्घनाशिने। नमः कालाय कलये कामितार्थप्रदाय च। नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय वेधसे विश्ववासिने। सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः। ऋषिकेशाय धैर्याय नमस्ते मोक्षदायिने। पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते। आग्रेसराय तुलाय आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय जितामित्राय जीविने। वेदवेद्याय विश्वाय नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने। धुरन्धराय धुर्याय धराधाराय ते नमः। नारायणाय सर्वाय राक्षसानीकवैरिणे गुह्याय गुह्यपतये गुरवे गुणधारिणे कारुण्याय शरण्याय कान्तायामृतमूर्तये केशवाय नमस्तेस्तु नमो दामोदराय च संकर्षणाय सर्वाय नमस्त्रैलोक्यपालिने भक्तप्रियाय हर्ये नमः सर्वार्तिनाशिने नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णु पाहि मां करुणाकर। अथ श्री अनन्तपद्मनाभमङ्गलस्तोत्रम्। श्रियः कान्ताय कल्याण निधये निधयेऽर्थिनां श्रीशेषशायिने अनन्त पद्मनाभाय मङ्गलम्। स्यानन्दूरपुरी भाग्य भव्यरूपाय विष्णवे आनन्दसिन्धवे अनन्त पद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे हरिलक्ष्मीसमेताय पद्मनाभाय मङ्गलम्। श्रीवैकुण्ठविरक्ताय शङ्खतीर्थाम्बुधिः तटे रमया रममाणाय पद्मनाभाय मङ्गलम्। अशेषचिदचिद्वस्तु शेषिणे शेषशायिने अशेषदायिने अनन्त पद्मनाभाय मङ्गलम्। यत्पदं परमं सेव्यं सदा पश्यन्ति सूरयः सेनापतिमुखास्तस्मै पद्मनाभाय मङ्गलम्। चतुर्मुखेश्वरमुखे पुत्रपौत्रादिशालिने समस्तपरिवाराय पद्मनाभाय मङ्गलम्। दिवाकर्यतीशान योगिहत्पद्मभावने परस्मै ब्रह्मणे अनन्त पद्मनाभाय मङ्गलम्। पराकुंसप्रबन्धोक्ति प्रथिताय परात्मने पूर्णाय महते अनन्त पद्मनाभाय मङ्गलम्। वञ्चिभूपशिरोरत्न रश्मिनीराजिताङ्घ्रये वञ्चिताखिलदायास्तु पद्मनाभाय मङ्गलम्। सर्वावयवसौन्दर्य सौवर्णसुषमायुषे सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम्। योगेश्वराय कृष्णाय नरसिंहाय योगिने योगमुद्राभिरामाय पद्मनाभाय मङ्गलम्। अनन्तपुरनाथाय निरन्तरदयामुचे अनन्तपद्मनाभाय नित्यश्रीः नित्यमङ्गलम्। इति श्री अनन्तपद्मनाभमङ्गलस्तोत्रम्। अथ श्री गरुडकवचम्। श्रीगणेशाय नमः। अस्य श्री गरुडकवचस्तोत्रमन्त्रस्य नारद ऋषिः, वैनतेयो देवता, अनुष्टुप्छन्दः। मम श्री वैनतेय प्रीत्यर्थे जपे विनियोगः। शिरो मे गरुडः पातु ललाटं विनतासुतः, नेत्रे तु सर्पः पातु कर्णौ पातु सुरार्चितः, नासिकां पातु सर्पारिः वदनं विष्णुवाहनः, सूर्यसुतानुजः कण्ठं भुजौ पातु महाबलः, हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः, नखान्नखायुधः पातु कच्छो मुक्तिफलप्रदः, स्तनौ मे विहगः पातु हृदयं पातु सर्पः, नाभिं पातु महातेजः कटिं पातु सुधाहरः, उरु पातु महावीरः। जानुनी चण्डविक्रमः। जङ्घे दण्डायुधः पातु गुल्फो विष्णुरथः सदा। सुपर्णः पातु मे पादौ तार्क्ष्यपादाङ्गुली तथा। रोमकूपानि मे वीरो त्वचं पातु भयापहा। इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदं यः पठेत् प्रातरुत्थाय विषदोषं प्रणश्यति। त्रिसन्ध्यं यः पठेन्नित्यं बन्धनात् मुच्यते नरः। द्वादशाहं पठेद्यस्तु मुच्यते शत्रुबन्धनात्। एकवारं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः। वज्रपञ्जरनामेदं कवचं बन्धमोचनम्। इति श्री नारदगरुणसंवादे श्रीगरुडकवचम्। अथ श्री विष्णुस्तुतिः। नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणाराशे नमस्ते नन्दविक्रम। गोविन्दाय सुरेशाय अच्युताय व्ययाय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे। लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः। अनन्तायादिबीजाय आद्यायाखिलरूपिणे। यज्ञाय यज्ञपतये माधवाय मुरारये जलस्थाय स्थलस्थाय सर्वगाय मलात्मने। सच्चिद्रूपाय सौम्याय नमः सर्वार्घनाशिने। नमः कालाय कलये कामितार्थप्रदाय च। नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय वेधसे विश्ववासिने। सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः। ऋषिकेशाय धैर्याय नमस्ते मोक्षदायिने। पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते। आग्रेसराय तुलाय आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय जितामित्राय जीविने। वेदवेद्याय विश्वाय नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने। धुरन्धराय धुर्याय धराधाराय ते नमः। नारायणाय सर्वाय राक्षसानीकवैरिणे। गुह्याय गुह्यपतये गुरवे गुणधारिणे। कारुण्याय शरण्याय कान्तायामृतमूर्तये। केशवाय नमस्तेस्तु नमो दामोदराय च। सङ्कर्षणाय सर्वाय नमस्त्रैलोक्यपालिने। भक्तप्रियाय हर्ये नमः सर्वार्तिनाशिने। नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णो पाहि मां करुणाकर। अथ श्री अनन्तपद्मनाभमङ्गलस्तोत्रम्। श्रियः कान्ताय कल्याण निधये निधयेऽर्थिनां। श्रीशेषशायिने अनन्त पद्मनाभाय मङ्गलं। स्यानन्दूरपुरी भाग्य भव्यरूपाय विष्णवे। आनन्दसिन्धवे अनन्त पद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे हरे लक्ष्मीसमेताय पद्मनाभाय मङ्गलम्। श्रीवैकुण्ठविरक्ताय शङ्खतीर्थाम्बुधेः तटे रमया रममाणाय पद्मनाभाय मङ्गलम्। अशेषचिदचिद्वस्तु शेषिणे शेषशायिने अशेषदायिने अनन्त पद्मनाभाय मङ्गलम्। यत्पदं परमं सेव्यं सदा पश्यन्ति सूरयः सेनापतिमुखास्तस्मै पद्मनाभाय मङ्गलम्। चतुर्मुखेश्वरमुखे पुत्रपौत्रादिशालिने समस्तपरिवाराय पद्मनाभाय मङ्गलम्। दिवाकर्यतीशान योगिहत्पद्मभावने परस्मै ब्रह्मणे अनन्त पद्मनाभाय मङ्गलम्। पराकुंसप्रबन्धोक्ति प्रथिताय परात्मने पूर्णाय महते अनन्त पद्मनाभाय मङ्गलम्। वञ्चिभूपशिरोरत्न रश्मिनीराजिताङ्घ्रये वञ्चिताखिलदायास्तु पद्मनाभाय मङ्गलम्। सर्वावयवसौन्दर्य सौवर्णसुषमायुषे सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम्। योगेश्वराय कृष्णाय नरसिंहाय योगिने योगमुद्राभिरामाय पद्मनाभाय मङ्गलम्। अनन्तपुरनाथाय निरन्तरदयामुचे अनन्तपद्मनाभाय नित्यश्रीः नित्यमङ्गलम्। इति श्री अनन्तपद्मनाभमङ्गलस्तोत्रम्। अथ श्री गरुडकवचम्। श्रीगणेशाय नमः। अस्य श्री गरुडकवचस्तोत्रमन्त्रस्य नारद ऋषिः, वैनतेयो देवता, अनुष्टुप्छन्दः। मम श्री वैनतेय प्रीत्यर्थे जपे विनियोगः। शिरो मे गरुडः पातु ललाटं विनतासुतः, नेत्रे तु सर्पः पातु कर्णौ पातु सुरार्चितः, नासिकां पातु सर्पारिः वदनं विष्णुवाहनः, सूर्यसूतानुजः कण्ठं भुजौ पातु महाबलः, हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः, नखान्नखायुधः पातु कच्छो मुक्तिफलप्रदः, स्तनौ मे विहगः पातु हृदयं पातु सर्पः, नाभिं पातु महातेजः कटिं पातु सुधाहरः, उरु पातु महावीरः जानुनी चण्डविक्रमः, जङ्घे दण्डायुधः पातु गुल्फो विष्णुरथः सदा, सुपर्णः पातु मे पादौ तार्क्ष्यपादाङ्गुली तथा, रोमकूपानि मे वीरो त्वचं पातु भयापहा। इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदं यः पठेत् प्रातरुत्थाय विषदोषं प्रणश्यति। त्रिसन्ध्यं यः पठेन्नित्यं बन्धनात् मुच्यते नरः, द्वादशाहं पठेद्यस्तु मुच्यते शत्रुबन्धनात्। एकवारं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः, वज्रपञ्जरनामेदं कवचं बन्धमोचनम्। इति श्री नारदगरुडसंवादे श्रीगरुडकवचम्। अथ श्री विष्णुस्तुतिः। नमस्ते देवदेवेश नमस्ते भक्तवत्सल, नमस्ते करुणाराशे नमस्ते नन्दविक्रम। गोविन्दाय सुरेशाय अच्युताय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे। लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः। अनन्तायादिबीजाय आद्यायाखिलरूपिणे। यज्ञाय यज्ञपतये माधवाय मुरारये जलस्थाय स्थलस्थाय सर्वगाय मलात्मने। सच्चिद्रूपाय सौम्याय नमः सर्वार्घनाशिने। नमः कालाय कलये कामितार्थप्रदाय च। नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय वेधसे विश्ववासिने। सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः। ऋषिकेशाय धैर्याय नमस्ते मोक्षदायिने। पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते। आग्रेसराय तुलाय आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय जितामित्राय जीविने। वेदवेद्याय विश्वाय नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने। धुरन्धराय धुर्याय धराधाराय ते नमः। नारायणाय सर्वाय राक्षसानीकवैरिणे। गुह्याय गुह्यपतये गुरवे गुणधारिणे। कारुण्याय शरण्याय कान्तायामृतमूर्तये। केशवाय नमस्तेस्तु नमो दामोदराय च। सङ्कर्षणाय सर्वाय नमस्त्रैलोक्यपालिने। भक्तप्रियाय हर्ये नमः सर्वार्तिनाशिने। नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णो पाहि मां करुणाकर। अथ श्री अनन्तपद्मनाभमङ्गलस्तोत्रम्। श्रियः कान्ताय कल्याण निधये निधयेऽर्थिनां। श्रीशेषशायिने अनन्त पद्मनाभाय मङ्गलं। स्यानन्दूरपुरी भाग्य भव्यरूपाय विष्णवे। आनन्दसिन्धवे अनन्त पद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे। हरिलक्ष्मीसमेताय पद्मनाभाय मङ्गलम्। श्रीवैकुण्ठविरक्ताय शङ्खतीर्थाम्बुधिः तटे। रमया रममाणाय पद्मनाभाय मङ्गलम्। अशेषचिदचिद्वस्तु शेषिणे शेषशायिने। अशेषदायिने अनन्त पद्मनाभाय मङ्गलम्। यत्पदं परमं सेव्यं सदा पश्यन्ति सूरयः। सेनापतिमुखास्तस्मै पद्मनाभाय मङ्गलम्। चतुर्मुखेश्वरमुखे पुत्रपौत्रादिशालिने। समस्तपरिवाराय पद्मनाभाय मङ्गलम्। दिवाकर्यतीशान योगिहत्पद्मभावने। परस्मै ब्रह्मणे अनन्त पद्मनाभाय मङ्गलम्। पराकुंसप्रबन्धोक्ति प्रथिताय परात्मने। पूर्णाय महते अनन्त पद्मनाभाय मङ्गलम्। वञ्चिभूपशिरोरत्न रश्मिनीराजिताङ्घ्रये वञ्चिताखिलदायास्तु पद्मनाभाय मङ्गलम्। सर्वावयवसौन्दर्य सौवर्णसुषमायुषे सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम्। योगेश्वराय कृष्णाय नरसिंहाय योगिने योगमुद्राभिरामाय पद्मनाभाय मङ्गलम्। अनन्तपुरनाथाय निरन्तरदयामुचे अनन्तपद्मनाभाय नित्यश्रीः नित्यमङ्गलम्। इति श्री अनन्तपद्मनाभमङ्गलस्तोत्रम्। अथ श्री गरुडकवचम्। श्रीगणेशाय नमः। अस्य श्री गरुडकवचस्तोत्रमन्त्रस्य नारद ऋषिः, वैनतेयो देवता, अनुष्टुप्छन्दः। मम श्रीवैनतेय प्रीत्यर्थे जपे विनियोगः। शिरो मे गरुडः पातु ललाटं विनतासुतः, नेत्रे तु सर्पः पातु कर्णौ पातु सुरार्चितः, नासिकां पातु सर्पारिः वदनं विष्णुवाहनः, सूर्यसूतानुजः कण्ठं भुजौ पातु महाबलः, हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः, नखान्नखायुधः पातु कच्छो मुक्तिफलप्रदः, स्तनौ मे विहगः पातु हृदयं पातु सर्पः, नाभिं पातु महातेजः कटिं पातु सुधाहरः, उरु पातु महावीरः जानुनी चण्डविक्रमः, जङ्घे दण्डायुधः पातु गुल्फो विष्णुरथः सदा, सुपर्णः पातु मे पादौ तार्क्ष्यपादाङ्गुली तथा, रोमकूपानि मे वीरो त्वचं पातु भयापहा। इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदं यः पठेत् प्रातरुत्थाय विषदोषं प्रणश्यति। त्रिसन्ध्यं यः पठेन्नित्यं बन्धनात् मुच्यते नरः, द्वादशाहं पठेद्यस्तु मुच्यते शत्रुबन्धनात्, एकवारं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः। वज्रपञ्जरनामेदं कवचं बन्धनमोचनम्। इति श्री नारदगरुडसंवादे श्रीगरुडकवचम्। अथ श्री विष्णुस्तुतिः। नमस्ते देवदेवेश नमस्ते भक्तवत्सल, नमस्ते करुणाराशे नमस्ते नन्दविक्रम, गोविन्दाय सुरेशाय अच्युतायाव्ययाय च, कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे, लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः, अनन्तायादिबीजाय आद्यायाखिलरूपिणे, यज्ञाय यज्ञपतये माधवाय मुरारये, जलस्थाय स्थलस्थाय सर्वगाय मलात्मने, सच्चिद्रूपाय सौम्याय नमः सर्वार्घनाशिने, नमः कालाय कलये कामितार्थप्रदाय च, नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः, विश्वेशाय विशालाय वेधसे विश्ववासिने, सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः, हृषीकेशाय धैर्याय नमस्ते मोक्षदायिने। पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते आग्रेसराय तुलाय आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय जितामित्राय जीविने वेदवेद्याय विश्वाय नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने धुरन्धराय धुर्याय धराधाराय ते नमः। नारायणाय सर्वाय राक्षसानीकवैरिणे गुह्याय गुह्यपतये गुरवे गुणधारिणे। कारुण्याय शरण्याय कान्तायामृतमूर्तये केशवाय नमस्तेस्तु नमो दामोदराय च। सङ्कर्षणाय सर्वाय नमस्त्रैलोक्यपालिने भक्तप्रियाय हर्ये नमः सर्वार्तिनाशिने। नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णो पाहि मां करुणाकर। अथ श्री अनन्तपद्मनाभमङ्गलस्तोत्रम्। श्रियः कान्ताय कल्याण निधये निधयेऽर्थिनां श्रीशेषशायिने अनन्त पद्मनाभाय मङ्गलम्। स्यानन्दूरपुरी भाग्य भव्यरूपाय विष्णवे आनन्दसिन्धवे अनन्त पद्मनाभाय मङ्गलम्। हेमकूटविमानान्तः भ्राजमानाय हारिणे हरिलक्ष्मीसमेताय पद्मनाभाय मङ्गलम्। श्रीवैकुण्ठविरक्ताय शङ्खतीर्थाम्बुधिः तटे रमया रममाणाय पद्मनाभाय मङ्गलम्। अशेषचिदचिद्वस्तु शेषिणे शेषशायिने अशेषदायिने अनन्त पद्मनाभाय मङ्गलम्। यत्पदं परमं सेव्यं सदा पश्यन्ति सूरयः सेनापतिमुखास्तस्मै पद्मनाभाय मङ्गलम्। चतुर्मुखेश्वरमुखे पुत्रपौत्रादिशालिने समस्तपरिवाराय पद्मनाभाय मङ्गलम्। दिवाकर्यतीशान योगिहत्पद्मभावने परस्मै ब्रह्मणे अनन्त पद्मनाभाय मङ्गलम्। पराकुंसप्रबन्धोक्ति प्रथिताय परात्मने पूर्णाय महते अनन्त पद्मनाभाय मङ्गलम्। वञ्चिभूपशिरोरत्न रश्मिनीराजिताङ्घ्रये वञ्चिताखिलदायास्तु पद्मनाभाय मङ्गलम्। सर्वावयवसौन्दर्य सौवर्णसुषमायुषे सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम्। योगेश्वराय कृष्णाय नरसिंहाय योगिने योगमुद्राभिरामाय पद्मनाभाय मङ्गलम्। अनन्तपुरनाथाय निरन्तरदयामुचे अनन्तपद्मनाभाय नित्यश्रीः नित्यमङ्गलम्। इति श्री अनन्तपद्मनाभमङ्गलस्तोत्रम्। अथ श्री गरुडकवचम्। श्रीगणेशाय नमः। अस्य श्री गरुडकवचस्तोत्रमन्त्रस्य नारद ऋषिः, वैनतेयो देवता, अनुष्टुप्छन्दः। मम श्री वैनतेय प्रीत्यर्थे जपे विनियोगः। शिरो मे गरुडः पातु, ललाटं विनतासुतः। नेत्रे तु सर्पः पातु कर्णौ पातु सुरार्चितः। नासिकां पातु सर्पारिः वदनं विष्णुवाहनः। सूर्यसुतानुजः कण्ठं भुजौ पातु महाबलः। हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः। नखान्नखायुधः पातु कच्छो मुक्तिफलप्रदः। स्तनौ मे विहगः पातु हृदयं पातु सर्पः। नाभिं पातु महातेजः कटिं पातु सुधाहरः। उरु पातु महावीरः जानुनी चण्डविक्रमः। जङ्घे दण्डायुधः पातु गुल्फो विष्णुरथः सदा। सुपर्णः पातु मे पादौ तार्क्ष्यपादाङ्गुली तथा। रोमकूपानि मे वीरो त्वचं पातु भयापहा। इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदं यः पठेत् प्रातरुत्थाय विषदोषं प्रणश्यति। त्रिसन्ध्यं यः पठेन्नित्यं बन्धनात् मुच्यते नरः। द्वादशाहं पठेद्यस्तु मुच्यते शत्रुबन्धनात्। एकवारं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः। वज्रपञ्जरनामेदं कवचं बन्धनमोचनम्। इति श्री नारदगरुणसंवादे श्रीगरुडकवचम्। अथ श्री विष्णुस्तुतिः। नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणाराशे नमस्ते नन्दविक्रम। गोविन्दाय सुरेशाय अच्युताय व्ययाय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे। लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः। अनन्तायादिबीजाय आद्यायाखिलरूपिणे। यज्ञाय यज्ञपतये माधवाय मुरारये। जलस्थाय स्थलस्थाय सर्वगाय मलात्मने। सच्चिद्रूपाय सौम्याय नमः सर्वार्घनाशिने। नमः कालाय कलये कामितार्थप्रदाय च। नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय वेधसे विश्ववासिने। सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः। ऋषिकेशाय धैर्याय नमस्ते मोक्षदायिने। पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते। आग्रेसराय तुलाय आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय जितामित्राय जीविने। वेदवेद्याय विश्वाय नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने। धुरन्धराय धुर्याय धराधाराय ते नमः। नारायणाय सर्वाय राक्षसानीकवैरिणे। गुह्याय गुह्यपतये गुरवे गुणधारिणे। कारुण्याय शरण्याय कान्तायामृतमूर्तये। केशवाय नमस्तेस्तु नमो दामोदराय च। सङ्कर्षणाय सर्वाय नमस्त्रैलोक्यपालिने। भक्तप्रियाय हर्ये नमः सर्वार्तिनाशिने। नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णु पाहि मां करुणाकर।